ओम श्री परमात्मने नमः। अथ गीताध्यानम्। ओम पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराण मुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं अम्बत्वा मनुषं दधामि भगवद्गीते भवद्वेषिणीं। नमोस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दाय तपत्र नेत्र येन त्वया भारद तैल पूर्णः प्रज्वालितो ज्ञानमय प्रदीप प्रपन्न पारिजाताय स्तोत्र वेत्रैकपाणये ज्ञान मुद्राय कृष्णाय गीतामृत दुहे नमः। वसुदेव सुतं देवं कंस चानूरमर्दनं देवकी परमानंदं कृष्णौ वंदे जगद्गुरुं। भीष्म द्रोण तडा जयत्रद जला गांधार नीलोत्पला शल्यग्राहवती कुकृपेन वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पांडवैरन नदी कैवर्त केशवः। पाराशर्यवशः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानकेशरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरहः पेपीयमानं मुदा भूयाद्भारतपङ्कजम् कलिमलः प्रद्वंशिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयसोघादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानन्दिने दिने सकृत् गीताम्बसि स्नानं संसारमलनाचनम्। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिश्रुता। भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिश्रुतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावः दोक्ता गोपालनन्दनः पार्थो वत्सुधीर्भोक्ता दुःखं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीतं एको देवो देवकी पुत्र एव एको मंत्र तस्य नामानि यानि कर्माप्येकन्तस्य देवस्य देवा। शान्तागारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेकवर्णं शुभांगं लक्ष्मीकांतं कमलनयनै योगिभृध्यानगम्यं
वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः तुन्मन्दि दिव्यैस्तवैः वेदैः साङ्कपदक्रमोपनिषदैर्गायन्ति यं गायन्ति यं सामगाः ध्यानावस्थितस्तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्नभिदुष्टुरासुरगणाः देवाय तस्मै नमः ॐ श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वद सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् उरुजित्कुन्दिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधध्वजोत्तम नायका मम सैन्यस्य संख्या तान् तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं विदमेकेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरु वृद्ध पितामह सिंहनादं विनद्योचैः शङ्खं धत्मौ प्रतापवान् तदशङ्खाश्च वेर्यश्च पनवानक गोमुखाः सहस्रैभाभ्य हन्यन्त शशब्दस्तु मूलोऽभवत् ततस्त्वेतैर्हयैर्युक्त ते मकतिस्यन्दनेष्टिथौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रधत्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं धत्मौ महाशङ्कं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नहुलस्सहदेवस्य सुघोष मणिपुष्पकौ काश्यश्च परमेश्वासः चिखण्टी च महारथः दृष्टद्युम्नो विराडश्च
सात्यकिच्छा पराजितः द्रुपतो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुक् पृथक् पृथक् सघोषो धातराष्ट्राणाम् हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कभिद्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच तेनयोरुभयोर्मध्ये रतं स्थापयमेच्युत यावदेथानिरीशेहम् योद्धुकामानवत्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेष्येऽहम् ययेतेत्रम् समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत तेन योरुभयोर्मध्ये तापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनीति तत्रापश्यस्तिथान् पार्थ पितॄनत पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सहीं तथा श्वशुरान् सुहृदश्चैव तेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषिधन्निधमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनः कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुच्छशरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्रते हस्तात् त्वक्षैव परिदह्यते शक्नोम्यवस्थातुं भ्रमतीव च मे मनः विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगास्तु कानि च तहं तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुरा पौत्राः श्याला सम्पन्दिनस्तथा एतान्नहन्तुमिच्छामि ध्नदोऽभिमधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु महीकृते निहत्य धातराष्ट्रान्नः का प्रीतिष्या जनार्दन पापमेवाश्रयेदस्मान्
हत्वैथान दता ततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कतन्नहेम कतन्नज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्नम् अधर्मोऽभिभवत्युतः वत्युत अधर्माभिभवात् कृष्ण प्रतुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डो दहक्रियाः दोषैरेतै कुलघ्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनु शुश्रुमो शुश्रुम अहो भत महत् पापं कर्तुव्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजन मुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपान् पाणयः धातराशारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनश्चङ्के रथोपस्त उपाविशत् विसृज्य शशरं चापम् शोकसंविघ्नमानसः ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ओम श्री परमात्मने नमः अथ द्वितीयोऽध्यायः चांक्ययोगः संचय उवाच तन्तता कृपया विष्टम् अश्रुपूर्णाकुलेक्षणम् विशिधन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतत्वा कश्मलमिदं विषमे समुपस्थितम् अनार्य जुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मा स्मगमः पार्थ नैतत्वयुपपद्यते शुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं संके द्रोणं च मधुसूदन इषुभिः प्रतियोच्यामि पूजार्हा वरिसूदन गुरुणः त्वा हि महानुभावान् श्रेयो भोक्तुं भैष्यमपि कलोहे हत्वार्थकामां तु गुरुनिहैव भुञ्जीय भोगान् रुधिर
प्रदिग्धान् न चैदत्वित्मक्खतरन्नो गरीयः यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामः ते वस्तिता प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वान् धर्म सम्मूढचेताः यच्छ्रेयस्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं ख्यातिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्याद् यच्चोकमुच्छोचनमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धम् राज्यं सुराणामपि ख्याधिपत्यम् सञ्जय उवाच एवमुक्त्वा हृषीकेशम् कुडाकेशः परन्तप नयोच्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत तेन योरुभयोर्मध्ये विषिधन्तमिधौ वचः श्री भगवानुवाच अशोच्या नन्वशोस्तत्त्वं प्रज्ञावादांश्च भाषे गतासून गतासूंश्च नानुशोषन्ति पण्डिताः नत्वेवाहं जातु नासं नत्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारय्यवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखः दुःखदाः आगमापायिनो नित्याः तिक्षस्व भारत यं हि न व्यतयन्त्येते पुरुषं पुरुषर्षभ तमधुःख सुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्य नित्यस्योक्ताः शरीरनः अनाशिनो प्रमेयस्य तस्माद्युज्यस्व भारत ययेनौ वेति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवितावो भविता वा न भूयः अजो नित्यः शाश्वता शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येनमजमव्ययं कथं स पुरुषः पार्थ सङ्घातयति हन्तिकम् पासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि सह्याति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः
नशोष्यति नशोषयति मारुतः अच्छेद्यो अच्छेद्यो यमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यसर्वगतस्थानुः अचलोऽयम् सनातनः अव्यक्तो यमचिन्त्योऽयम् अविकार्यो यमुच्यते तस्मादेव विदित्वैनम् नानुशोषितुमर्हसि अथ चैनं नित्यजातं नित्यवाम मन्यसे मृतम् तथापि त्वं महाभागस्य जातस्य हि ध्रुवस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्ताधीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान् निधनान्येव तत्र का परिधेवना आचार्यवत् पश्यति कश्चिदेनम् आचार्यवद्वदति तथैव चान्यः आचार्यवच्चैनमन्यश्चुनोति श्रुत्वाप्येनौ वेदन शैव कश्चित् देही नित्यमवद्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्बितुमर्हसि धर्म्याज्जि युद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छ्या चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अत चेत्थविमम् धर्म्यम् सङ्ग्रामन् न करिष्यति ततस्वधर्मकी कीर्तिम् च हित्वा पापम् वाप्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणातु परतम् मन्त्यन्ते त्वाम् महारथाः येषाम् च त्वम् बहुमतः भूत्वा यास्यति लाघवम् अवाश्यवादां च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरन्नु किम् हतो वा प्राप्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे तमे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युध्यस्व नैवं पापमवाप्यसि एषा ते भीता सांख्ये बुद्धिर्योगे त्वमां शृणु बुद्धाय युक्तो यया पार्थ कर्मबन्धम् प्रहाष्यसि नेहाभिक्रम नाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्ध्यो व्यवसायिनां यामि मां
पुष्पिता वाचम प्रवदन्त्य विपश्चितम् विपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात् कामात् मानस सर्वगर्व स्वर्गपराः जन्म कर्म फल प्रदान क्रिया विशेष बहुलाम भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रका प्रसक्तानां तया पहृत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निद्विन्द्वो नित्य सत्त्वस्तः निर्योगक्षेम आत्मवान् यावानर्त उदपाने सर्वतः संप्लुदोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु गताचन मा कर्मफलहेतुर्भूः मा ते सङ्गेष्वकर्मणि योगस्तत्कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्य सिद्धौ च समो भूत्वा समत्वयोग उच्यते धूरेण ह्यवरं कर्म बुद्धियोगा योगाद् धनञ्जय बुद्धौ शरणमन्विच्य कृपन्नाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगं योह कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणाः जन्मबन्ध विनिर्मुक्ताः पतं गच्छन्त्य नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तथा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्यसि अर्जुन उवाच स्थितः प्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितदिं किं प्रभाषेत किमासीत् व्रजते किं श्रीभगवानुवाच व्रजहाति यथा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः इतः प्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः तितधीर्मुनिरुच्यते यस्सर्वत्रानभिर्नेगः तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यथा संहरते चायं
कर्मोघानि व सर्वशः इन्द्रियानिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् विषयान् पुंसः संगस्तेषु भजायते संघात् संजायते कामक्रोधो विजायते क्रोधाद् भवति सम्मोहं मामोहः सम्मोहात् संमृति विभ्रमः श्रुतिभ्रंशाद् बुद्धिर्नाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियेषु इन्द्रियेश्वरन् इन्द्रियैश्वरन् आत्मवश्यैर्विधेयात्मा प्रसादमधि गच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशुः बुद्धि पर्यवर्ति वर्तिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चा भावयत शान्तिः अशान्तस्य कुतश्चुकम् इन्द्रियाणां हि चरताम् जन्मनोऽनुविधीयते तदस्य हरति प्रज्ञाम् वायुर्नावमि वम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियानिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्दि शय्यमी यस्यां जाग्रति भूतानि या निशा पश्यतो मुनेः आपूर्यमानां अचलप्रतिष्ठं समुद्रमाप प्रवश्यन्ति यद्वत् तत्वत्कामायं प्रवशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमान् चरति निःसृपः निर्ममो निरहङ्कारः शशान्तिमधिगच्छति एषा भ्रांहि स्थिति पार्थ नयनां प्राप्य विमुह्यति स्थितत्वास्यामन्काले मन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्तु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ श्रीपरमात्मने नमः।
अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच, जायसि चेत् कर्मणस्ते माता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मा नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे, ततेकौ वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच, लोकेऽस्मिन् द्विधिता विनिष्टा पुरा प्रोक्त मयानद ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां, न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते, न च सन्न्यस्तनादेव सिद्धिं समधिगच्छति, न हि कश्चिच्छनमपि यातु तिष्ठत्य कर्म कृते। कार्यते ह्यवशक् कर्म सर्वप्रकृतिजैर्गुणैः, कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारश्च उच्यते। यस्मिन्द्रियाणि मनसा नियम्यारभजेऽर्जुन, कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्य कर्मणः, शरीरयात्रापि च ते न प्रसिद्ध येद कर्मणः। यज्ञात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः, तदर्थं कर्म कौन्तेय मुक्तसङ्घः समाचर। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः, अनेन प्रसविष्यध्वम् एतवोत्विष्ट कामदुक् देवान् भावयतानेन, ते देवा भावयन्तु वः परस्परं भावयन्तः। श्रेयः परमवाप्यत इष्टान् भोगान् हि वो देवाः, दाश्यन्ते यज्ञभाविताः। तैर्तत्तान्न प्रधायैभ्यः, यो भुङ्क्ते तेन एव सः। यज्ञशिष्टाश्चिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः, भुञ्जते ते त्वकं पापः। ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि, पर्जन्यादन्न सम्भवः। यज्ञात् भवति पर्जन्यः यज्ञः कर्म तमुद्भवः। कर्म ब्रह्मोद्भवो विद्धि ब्रह्माक्षर तमुद्भवम्, तस्मात् सर्वगतं ब्रह्म नित्यै यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्त्यति नानुवर्तयतीहयः, अघायुरिन्द्रिया रामः मोघं पार्थ स जीवति। यस्वात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः, आत्मन्येवे च सन्तुष्टः। तस्य कार्यन्न विद्यते नैव तस्य कृते नाथः, नाकृतेनेह कश्चन, न साष्ट्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्त
सततम् कार्यं कर्म समाचर असक्तो चाशरन् कर्म परमाप्नोति पुरुषः कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि तं पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेयः तत्तदेवेतरो जनः सयत् प्रमाणं कुरुते लोकस्तद्ध धनुवर्तते न मे पाता स्थिति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यम् वर्तयेव च कर्मणि यदि ह्यहन्न वर्तेयम् जातु कर्मण्य तन्द्रिति तन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः देयुरिमे लोकाः न कुर्यां कर्म चेतः चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः शक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांसता सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिमेधं जनयेत् अज्ञानं कर्म संगिनां जोषयेत सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियकर्माणि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्थु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्तान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसः चेतसा निराशी निर्ममो भूत्वा युज्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते चेपि कर्मभिः ये त्वे तदभ्यस सूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढास्तान् विद्दिनश्चान चेतसः तदृशन् चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं प्रकृति यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रगेद्वेषौ व्यवस्थितौ तयोर्न वशमगच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अतकेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नापि वार्ष्णेय बलादिन
भलाधिवनियोजितः श्री भगवान वाच कामयेश क्रोधयेशः रजोगुण समुद्भवः महाशनो महापाप्मा विद्धेनमिह चैवैरिणाम् धूमेना व्रियते वह्निः यथा धर्षो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेतमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनो बुद्धिः अश्या अत्याधिष्ठानमुच्यते एतैर्विमोह विमोहयत्येषः ज्ञानमावृत्य देहिनं तस्मात्त्वमिन्द्रियान् याधौ नियम्य भरधर्षभ पाप्मानं प्रजहित्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परान्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संसत् भ्यात्मानमात्मना जहिश्चत्रुं महाबाहो कामरूपं दुरासदंसदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः ॐ श्री परमात्मने नमः अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः श्रीभगवानुवाच इमौ विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परंपरा प्राप्तं इमं राजस्य यो विदुः तकालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रगस्यं हेतुदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेद सर्वाणि न त्वं वेत परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरो स्वरोऽपि शन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्म मायया यथा यथा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्मकर्म च मे दिव्यम् एवयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति शोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रभत्यन्ते
ताम ततैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्तैः देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं नमां कर्मणि नमां कर्माणि लिम्बन्ति न मे कर्म फले स्पृहा इति मायोभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यञ्च विकर्मणः अकर्मणश्च बोद्धव्यं गगना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु युक्तकृत् न कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माण कर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलाशङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृशालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्कस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञाय चरतं कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्राणिन्द्रियान् यन्ये संयमाग्निषु जुह्वति शब्दान् विषयान् यन्ये शब्दादीन् विषयान् यन्ये इन्द्रियाग्निषु जुह्वति सर्वाणिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वदिज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्ततापरे स्वाध्यायज्ञानयज्ञाश्च यतयः संक्षितव्रताः अपाने जुह्वदि प्राणम् प्राणे पानन्ततापरे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्य यस्यास्य न्यायल्योत्योऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमम् एवं बहुविधा यज्ञाः वितथा ब्रह्मणो मुखे कर्मजान् विद्धि
तान सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वां कर्माकिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः दर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्य शेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लेनैव ऋजिनं संतरिष्यसि अतैधांसि तमिद्योग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्त्वयोगसंसिद्धः कालेनात्मनि विन्दति श्रद्धा वाल्लभते ज्ञानं तत्परश्चयते तय्यतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्च श्रद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं कृत्सञ्ज्ञानासीनात्मनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः ॐ श्रीपरमात्मने नमः अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगञ्च शंचसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासा कर्मयोगो विशिष्यते ज्ञेयस्तस्नित्यसन्न्यासी यो न द्वेष्टित काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते शाङ्क्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यौ प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगञ्च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तु मयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नापि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्
पश्यन् शृण्वन् पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिशन् निमिशन्नपि इन्द्रियानिन्द्रियार्थेषु वर्तन्तैति धारयन् ब्रह्मण्याधाय कर्माणि तं कन्त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति तं कन्त्यक्त्वात्मशुद्धये कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले शक्तौ निबध्यते सर्वकर्माणि मनसा तन्यस्यास्ते सुखौ वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजिज प्रभुः न कर्म फलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कश्चित् पापं न चैव सुकृदौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषान्नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तानिष्टास्तत् परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनी शुनिश्चैव स्वपाकेश पण्डिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नाद्विजे प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं सब्रह्मयोगयुक्तात्मा सुखमक्ष्यमश्नुते ये हि सम्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यत् सोढुम् प्राक् शरीर विमोक्षनात् कामक्रोधोद्भवेगम् सयुक्तस्तसुखी नरः योऽन्तः सुखोऽन्तरा रामः तथान्तर्ज्योतिरेव यः च योगी ब्रह्म निर्वाणम् ब्रह्मभूतोऽधि गच्छति लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतिनायतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापाणौ समौ कृत्वा नसाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधः यः सदा मुक्त एव सः भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुखदं सर्वभूतानां
ज्ञात्वा मां शान्ति मृच्छति ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः ॐ श्रीपरमात्मने नमः अथ षष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं संन्यासमिति प्राहुः यो हन्तव्यद्धि पाण्डव न ह्यसन्न्यस्त संकल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमःकारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसाधयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजितः अनात्मनस्तु सर्वशत्रुत्वे वर्तेतात्मैव चत्रुवत् हितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण शीतोष्ण सुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्म काञ्चनः सुहृन्मित्रार्युदासीन मध्यस्थ मध्यस्थदेश्वबन्धुः द्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यचचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरो ग्रीवम् धारयन्न चलं स्थिरः सम्प्रेक्ष्य नासिकाग्रंसं दिशच्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्च नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चापि स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहाराविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातष्टः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जत युञ्जतो
योगमात्मनः यत्रो परमते चित्तं निरुद्धयोगक्षेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमाति यान्ति खय्यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेति वेति यत्र न चैवायं तितश्चालित तत्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नादिकन्ततः यस्मिन् स्थितौ न दुःखेन गुरुणापि विचाल्यते तव्विद्याद् दुःखसंयोगवियोगयोग संहितं तनिश्चयेन योक्तव्यः योगो निर्विन्न चेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य तमन्ततः शनैः शनैरुपरमेत् भूत्या धृतिगृहीतया आत्मसंततं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव्यवशन् नयेत् प्रशान्तमनसं हीनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं तथात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितौ स्थितयो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योयै योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहन्न पश्यामि चञ्चल स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाति बलवदृढं तस्याहन्निग्रहं मन्ये वायोरिवशु दुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गुह्यते असह्यतात्मना योगः दुष्प्रापैति मे मतिः वश्यात्मना तु यतता शक्योवाप्तु मुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्छलित मानसः अप्राप्य योग संसिद्धिं काङ्गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण केतुमर्हस्य शेषतः वदन्य संशयस्यास्य चेता न क्षुपपद्यते
श्री भगवान वाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते नहि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृता लोकान् उषित्वा शाश्वतिष्ठमाः शुचीनां श्रीमताङ्गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदिदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्व देहिकं यतते च ततो भूयः तं सिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते च वशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगीशं शुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति पराङ्गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्योश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां तमे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।